श्रीवेङ्कटेश्वरस्वामी अष्टोत्तरशतनामावळि ॐ श्रीवेङ्कटेशाय नमः ॐ श्रीनिवासाय नमः ॐ लक्ष्मीपतये नमः ॐ अनामयाय नमः ॐ अमृताशाय नमः ॐ जगद्वन्द्याय नमः ॐ गोविन्दाय नमः ॐ शाश्वताय नमः ॐ प्रभवे नमः ॐ शेषादनिलयाय नमः ॐ देवाय नमः ॐ केशवाय नमः ॐ मधुसूदनाय नमः ॐ अमृताय नमः ॐ माधवाय नमः ॐ कृष्णाय नमः ॐ श्रीहरये नमः ॐ ज्ञानपञ्जराय नमः ॐ श्रीवत्सवक्षसे नमः ॐ सर्वेशाय नमः ॐ गोपालाय नमः ॐ पुरुषोत्तमाय नमः ॐ गोपीश्वराय नमः ॐ परस्मै ज्योतिषे नमः ॐ वैकुण्ठपतये नमः ॐ अव्ययाय नमः ॐ सुदातनवे नमः ॐ यादवेन्द्राय नमः ॐ नित्ययौवनरूपवते नमः ॐ चतुर्वेदात्मकाय नमः ॐ विष्णवे नमः ॐ अच्युताय नमः ॐ पद्मिनीप्रियाय नमः ॐ धरापतये नमः ॐ सुरपतये नमः ॐ निर्मलाय नमः ॐ देवपूजिताय नमः ॐ चतुर्भुजाय नमः ॐ चक्रधराय नमः ॐ त्रिधाम्ने नमः ॐ त्रिगुणाश्रयाय नमः ॐ निर्विकल्पाय नमः ॐ निष्कळङ्काय नमः ॐ निरान्तकाय नमः ॐ निरञ्जनाय नमः ॐ विराभासाय नमः ॐ नित्यतृप्ताय नमः ॐ निर्गुणाय नमः ॐ निरुपद्रवाय नमः ॐ गदाधराय नमः ॐ शर्कपाणय नमः ॐ नन्दकिने नमः ॐ शङ्कधारकाय नमः ॐ अनेकमूर्तये नमः ॐ अव्यक्ताय नमः ॐ कटिहस्ताय नमः ॐ वरप्रदाय नमः ॐ अनेकात्मने नमः ॐ दीनबन्धवे नमः ॐ आतलोकाभयप्रदाय नमः ॐ आकाशराजवरदाय नमः ॐ योगिरुत्पद्ममममममममममममन्दिराय नमः ॐ ॐ दामोदराय नमः ॐ जगत्पालाय नमः ॐ पापाग्नाय नमः ॐ भक्तवत्सलाय नमः ॐ त्रिविक्रमाय नमः ॐ शिंशुमाराय नमः ॐ जटामकुटशोभिताय नमः ॐ करण्डकाय नमः ॐ नीलमोघश्यामतनवे नमः ॐ बिल्वपत्रार्चनप्रियाय नमः ॐ जगद्व्यापिने नमः ॐ जगत्कर्त्रे नमः ॐ जगत्साक्षिण्ये नमः ॐ जगत्पतये नमः ॐ चिन्तितार्थप्रदाय नमः ॐ जिष्णवे नमः ॐ दार्हाय नमः ॐ दशरूपवते नमः ॐ देवकीनन्दनाय नमः ॐ शौरये नमः ॐ हयग्रीवाय नमः ॐ जनार्दनाय नमः ॐ कन्याश्रवणतारेज्याय नमः ॐ पीताम्बरतराय नमः ॐ अनघाय नमः ॐ वनमालिने नमः ॐ पद्मनाभाय नमः ॐ मृगयासक्तमनसाय नमः ॐ अश्वारूढाय नमः ॐ खड्गधारिणे नमः ॐ जनार्दनसमुत्सुकाय नमः ॐ घनसारलसन्मध्यकस्तूरितिलकोज्ज्वलाय नमः ॐ सच्चिदानन्दरूपाय नमः ॐ जगन्मङ्गलदायकाय नमः ॐ यज्ञरूपाय नमः ॐ यज्ञभोक्त्रे नमः ॐ चिन्मयाय नमः ॐ परमेश्वराय नमः ॐ परमार्थप्रदायकाय नमः ॐ शान्ताय नमः ॐ श्रीमते नमः ॐ दोर्दण्डविक्रमाय नमः ॐ परात्मराय नमः ॐ परस्मै ब्रह्मणे नमः ॐ श्रीविभवे नमः ॐ जगदीश्वराय नमः इति श्रीवेङ्कटेश्वर